Start recording with the AA company. ॐ श्री गुरुभ्यो नमः। हरिः ॐ। शुक्लाम्बरधरौ विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुदेवो महेश्वरः गुरुसाक्षात् परब्रह्म तस्मै श्री गुरवे नमः। सरस्वती नमस्तुभ्यं वरदे कामरूपिणी विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। ध्यानम् पीताम्बरं करविराजितशङ्खचक्रकौमोदकी सरसिजं करुणासमुद्रम् राधा सहायमतिसुन्दरमन्दहासं वातालयेशमनिशं हृदि भावयामि। ॐ नमो भगवते वासुदेवाय। ॐ श्रीकृष्णाय परब्रह्मणे नमः। अथ श्रीमन्नारायणीयं प्रथमं दशकम् श्रीभगवन्महिमानुवर्णनम् सान्द्रानन्दावबोधात्मकमनुपमितं कालदेशावधिभ्यां निर्मुक्तं नित्यमुक्तं निगमशतसहस्रेण निर्भास्यमानम् अस्पष्टं दृष्टमात्रे पुनरुवृपुरुषार्थात्मकं ब्रह्म तत्त्वम् तत्तावद्भाति साक्षात् गुरुपवनपुरे हन्तभाग्यं जनानाम्। एवं दुर्लभ्य वस्तुन्यपि सुलभतया हस्तलब्धे यतन्यत् तन्वा वाचाधिया वा भजति पदजनः क्षुद्रतैव स्फुटेयम्। एते तावत् वयन्तु स्थिरतरमनसा विश्वपीडापहत्यै निःशेषात्मानमेनं गुरुपवनपुराधीशमेवाश्रयामः। सत्त्वय्यत्तत्पराभ्यामपरिकलनतो निर्मलं तेन तावत् भूतैर्भूतेन्द्रियैस्ते वपुरुति बहुशः श्रूयते व्यासवाक्यम्। तत्स्वच्छत्वात्यदच्छादिथ परसुखचिद्गर्भनिर्भासरूपम् तस्मिन् धन्यारमन्ते श्रुतिमतिमधुरे सुग्रहे विग्रहे ते निष्कम्पे नित्यपूर्णे निरवधि परमानन्द पीयूषरूपे निर्लीनानेकमुक्ता बलिसुभगतमे निर्मल ब्रह्म सिन्धौ कल्लोलोल्लासतुल्यं खलु विमलतरं सत्त्वमाहुस्तदात्मा तस्मान्नो निष्कलस्त्वं सकल इति वचस्त्वत्कलास्वेव भूमन् निर्व्यापारोऽपि निष्कारणमज भजसे यत्क्रियामीक्षणाख्याम् तेनैवोदेति लीना प्रकृतिरसति कल्पापि कल्पादिकाले तस्याः संशुद्धमंशं कमपि तमतिरोधायकं सत्त्वरूपम् सत्त्वं धृत्वा तथासि स्वमहिम विभवा कुण्ठवैकुण्ठरूपम् तत्ते प्रत्यग्रधाराधरललितकला यावली केलिकारम् लावण्यस्यैकसारं सुकृतिजनदृशां पूर्णपुण्यावतारम् लक्ष्मी निःशङ्खलीला निलयनममृतस्यन्दसन्दोहमन्तः शिञ्चत् सञ्चिन्तकानां वपुरनुकलये मारुतागारनाथ कष्टाते सृष्टिचेष्टा
बहुतर भवखेदावगा जीवभाजाम् इत्येवं पूर्वमालोचितमचितमया नैव मत्याभिजाने नो चेत् जीवा कथौ वा मधुरतरमिदं त्वत्वपुश्चित्रसार्द्रम् नेत्रैः श्रोत्रैश्च पीत्वा परमरससुधां भोतिपूरे रमेरन् नम्राणां सन्निधत्ते सततमपि पुरस्थैरनभ्यर्थितानभ्यर्थान् कामानजस्रम् वितरति परमानन्दसान्द्रां गतिं च इत्थन्निःशेषलभ्यो निरवधिकफलः पारिजातो हरे त्वम् क्षुद्रन्तं शक्रवाटी द्रुममभिलषति व्यर्थमथिव्रजोऽयम् कारुण्यागाममन्यन् तदधि खलु परेष्वात्मदस्त्वौ विशेषात् ऐश्वर्याधीशतेऽन्ये जगति परजनेष्वात्मनोऽपीश्वरस्त्वम् त्वय्युत्सैरारमन्ति प्रतिपदमधुरे चेतना स्फीतभाग्याः त्वञ्चात्मा रामये वेद्यतुलगुणगणाधारशौरे नमस्ते ऐश्वर्यं शङ्करादीश्वर विनियमनं विश्वतेजोहराणां तेजःसंहारि वीर्यौ विमलमपि यशो निःस्पृहैश्चोपगीतम् अङ्गासङ्गाशदा श्रीरखिलविदसि न क्वापि ते शङ्खवार्ता तद्वाताकारवासिन् मुरहर भगवच्छब्दमुख्याश्रयोऽसि इति श्रीमन्नारायणीये श्रीभगवन्महिमानुवर्णनं नाम प्रथमं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ द्वितीयं दशकं श्रीभगवद्रूपवर्णनम् सूर्यस्पर्धिकिरीटमूर्ध्वतिलखप्रोथासि फालान्तरम् कारुण्याकुलनेत्रमार्द्रहसितोल्लासं सुनासापुटम् गण्डोद्यन्मकराभकुण्डलयुगं कण्डोज्ज्वलत्कौस्तुभम् त्वद्रूपौ वनमाल्यहारपटलः श्रीवत्सदीप्रं भजे केयूराङ्गदकङ्कणोत्तममहारत्नाङ्कुलीयाङ्कितः श्रीमद्बाहुचतुष्कसङ्गतगदा शङ्खारि पङ्केरुहाम् काञ्चित् काञ्चन काञ्चिलाञ्चितलसत्पीताम्बरालम्बिनीम् आलम्बे विमलाम्बुजद्युतिपदामूर्तिं तवातिच्छिदम् यत्रैलोक्यमहीयसोऽपि महितं सम्मोहनं मोहनात् कान्तं कान्तिनिधानतोऽपि मधुरं माधुर्यधुर्यादपि सौन्दर्योत्तरतोऽपि सुन्दरतरं त्वत्रूपमाश्चर्यतोऽप्याश्चर्यं भुवनेन कस्य कुतुकं पुष्णाति विष्णो विभो तत्तादृङ् मधुरात्मकं तव वपुः सम्प्राप्य सम्पन्मयी सा देवी परमोत्सुका चिरतरन्नास्ते स्वभक्तेष्वपि तेनास्यापदकष्टमच्युत विभो त्वद्रूपमानोज्ञकप्रेमस्थैर्यमयात चापलफलात् चापल्यवातोदभूत् लक्ष्मीस्तावकरामनीयकहृदैवेयं परे स्वस्थिरेत् यस्मिन्नन्यदभिप्रमाणमधुना वक्ष्यामि लक्ष्मीपते येद्वध्यानगुणानुकीर्तनरसासक्ता हि भक्ता जनाः तेष्वेषा वसति स्थिरैव दयितः प्रस्तावदत्तादरा एवं भूतमनोज्ञतान वसुधा निष्यन्द सन्दोहनम्
त्वत्रूपं परचिद्रसायनमयं चेतोहरन् शृण्वताम् सत्यप्रेरयते मतिं मदयते रोमाञ्चयत्यङ्गखम् व्यासिञ्चत्यपि शीतबाष्पविसरैरानन्दमूर्च्छोद्भवैः एवं भूततया हि भक्त्यभिहितो योगः स योगद्वयात् कर्मज्ञानमयादृशोत्तमतरो योगीश्वरैर्गीयते सौन्दर्यैकरसात्मके त्वयि खलु प्रेम प्रकर्षात्मिका भक्तेर्निश्रममेव विश्वपुरुषैर्लभ्या रमावल्लभ निष्कामन्यतस्वधर्मचरणै यत्कर्म योगाभितम् तत्तूरेत्यफलै यदौपनिषतज्ञानोपलभ्यन् पुनः तत्त्वव्यक्ततया सुदुर्गमतरं चित्तस्य तस्मात् विभो त्वत्प्रेमात्मकभक्तिरेव सततं स्वादीयसी श्रेयसी अत्यायासकराणि कर्मपटलान् याश्चर्यनिर्यन्मलाः बोधे भक्तिपथेऽथवाप्युचिततामायान्ति किं तावता क्लिष्टा तर्कपथे परन्तव वपुर्ब्रह्माख्यमन्ये पुनः चित्तात्रत्वमृते विचिन्त्य बहुभिः सिद्ध्यन्ति जन्मान्तरैः वद्भक्तिस्तु कथारसामृतजरी निर्मज्जनेन स्वयं सिद्ध्यन्ति विमलप्रबोधपदवीमक्लेशतस्तन्वती सत्यः सिद्धिकरी जयत्ययि विभो सैवास्तु मे त्वत्पदप्रेम प्रौढिरसाद्रतातृततरं वातालयाधीश्वर इति श्रीमन्नारायणीये श्रीभगवद्रूपवर्णनं नाम द्वितीयं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ तृतीयं दशकं भक्तस्वरूपवर्णनं भक्तिप्रार्थनाच्च पठन्तो नामानि प्रमथभरसिन्धौ निपतिताः स्मरन्तो रूपन्ते भरत कथयन्तो गुणकथाः चरन्तो ये भक्तास्त्वयि खलु रमन्ते परममुने अहं धन्या मन्ये समधिगत सर्वाभिलषितान् तदक्लिष्टं कष्टं तव चरणसेवारसभरेऽप्यनासक्तं चित्तं भवति पदविष्णो कुरु दयां भवत्पादाम्भोजस्मरणरसिको नाम निवहान् अहङ्गायं गुहचन विवत्स्यामि विजने कृपाते जाता चेत् किमिव न हि लभ्यन्तनुभृतां मदीयक्लेशौख प्रशमनदशा नाम कियती न के लोकेऽस्मिन्न निशमयि शोकाभिरहिताः भवद्भक्ता मुक्ता सुखगतिमसक्ता विदधते मुनिप्रौढारूढा जगदि खलु कूडात्मगतयः भवत्पादाम्भोज स्मरण विरुजो नारदमुखाः चरन्ति शश्वैरं सतत परिनिर्भात परचित् सदानन्दाद्वैत प्रसर परिमग्नाः किमपरम् भवद्भक्तिस्फीता भवतु मम सैव प्रशमयेत् अशेषक्लेशौखन्न खलु हृदि सन्देहकनिका न चेद्व्यासस्योक्तिस्तव च वचनन्नैगमवचः भवेन्मिथ्यारथ्या पुरुषवचन प्रायमखिलम्
भवद्भक्तिस्तावत् प्रमुखमधुरात् त्वद्गुणरसात् किमप्यारूढा चेत् अखिल परिताप प्रशमनी पुनश्चान्ते स्वान्ते विमल परिबोधोदयमिलन् महानन्दाद्वैतन् दिशति किमतः प्रार्थ्यमपरम् विधूय क्लेशान् मे कुरु चरणयुग्मन् धृतरसम् भवच्छेत्र प्राप्तौ करमपि च ते पूजनविधौ भवन्मूर्त्यालोके नयनमथते पादतुलसी परिघ्राणे घ्राणम् श्रवणमपि ते चारुचरिते प्रभूदाधिव्याधिप्रसभचलिते मामकहृति त्वदीयन्तद्रूपम् परमसुखचिद्रूपमुदीयात् उदञ्चद्रो माञ्चोखलित बहुहर्षाश्रुनिवहः यथा विस्मर्यासं दुरुपशमपीडा परिभवान् मरुद्गेहाधीशत्वयि खलु पराञ्चोऽपि सुखिनः भवत्स्नेही सोऽहं सुबहु परितप्ये च किमिदम् अकीर्तिस्ते मा भूद्वरद गदभारं प्रशमयन् भवद्भक्तोत्तंसं झटिति कुरु मां कंसधमन किमुक्तैर्भूयोभिस्तव हि करुणा यावदुदीयादगन्तावद्देव प्रहितविविधार्थप्रलपितः पुरक्लुप्ते पादे वरद तव नेष्यामि दिवसान् यथाशक्ति व्यक्तन् नतिनुति निषेवा विरचयन् इति श्रीमन्नारायणीये भक्तस्वरूपवर्णनं नाम भक्तिप्रार्थना चेति तृतीयं दशकं समाप्तम् नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते।